जश्चामे परासावश्चामे परायातिष्यामे परासीतिष्यामे धीतिष्यामे करातुष्यामे सवारश्यामे श्लोकश्यामे शदावश्चामे श्रुतिष्यामे ज्योतिष्यामे सवश्यामे जदनेनाकल्पन्ताम् प्राणश्यामे पानश्यामे व्यानश्यामे सुश्यामे चित्तञ्च मा आधीतञ्च मे वाक्च मे मानश्चामे चक्षुष्यामे श्रोत्रञ्च मे दक्षश्च मे बालञ्च मे जदनेनाकल्पन्ताम् ओजश्च मे सहश्च मा आत्मा च मे तनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थीनि च मे परुग्मुखि च मे शरीराणि च मा आयुष्य मे जरा च मे जदनेन कल्पन्ताम् ज्येष्ठ्यञ्च मा आधिपत्यञ्च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रथिमा च मे वरेखिमा च मे द्राघिमा च मे वृद्धञ्च मे वृद्धिश्च मे जदनेन कल्पन्ताम् सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे विषवञ्च मे महश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जानख्यमाणं च मे सूक्तञ्च मे सुकृतञ्च मे जदनेन कल्पन्ताम् ऋतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नामित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सुखाश्च मे सुदिनञ्च मे जदनेन कल्पन्ताम् जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विषवञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सुश्च मे प्रसूश्च मे सीरञ्च मे लयश्च मे जदनेन कल्पन्ताम् शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमानश्च मे भागश्च मे द्रविणञ्च मे भद्रञ्च मे श्रेयश्च मे वासीयश्च मे जशश्च मे जदनेन कल्पन्ताम् ऊर्च मे सूनृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधु च मे सग्धिश्च मे सपीतिश्च मे गृघश्च मे वृष्टिश्च मे जैत्रञ्च मा औद्भिद्यञ्च मे जदनेन कल्पन्ताम् रायुष्य मे रायुष्य मे पुष्टञ्च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णञ्च मे पूर्णतरञ्च मे कुयवञ्च मे क्षितञ्च मेऽन्नञ्च मे क्षुच्च मे जदनेन कल्पन्ताम् वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुगञ्च मे सुपथ्यञ्च म अर्धञ्च म अर्धिश्च मे क्लिप्तञ्च मे क्लिप्तिश्च मे मातुश्च मे सुमातुश्च मे जदनेन कल्पन्ताम् व्रीहयश्च मे जवाश्च मे माखाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे णावश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जदनेन कल्पन्ताम् अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे श्यामञ्च मे लोहञ्च मे सीसञ्च मे त्रपु च मे जदनेन कल्पन्ताम्। अग्निश्च मा आपश्च मे वीरुधश्च मा ओखधयश्च मे कृष्टापचियाश्च मे कृष्टापचियाश्च मे ग्राम्याश्च मे पाशव आरण्याश्च मे वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे यत्नेन कल्पन्ताम् वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मेऽर्थश्च म एमश्च म इत्या च मे गतिश्च मे यत्नेन कल्पन्ताम् अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सारस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे यत्नेन कल्पन्ताम् मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे मारुतश्च म इन्द्रश्च मे विषवे च मे देवा इन्द्रश्च मे यत्नेन कल्पन्ताम् पृथिवी च म इन्द्रश्च मेऽन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे यत्नेन कल्पन्ताम् अग्मुषुश्च मे रश्मिश्च मे दाभ्यश्च मे दीपातिश्च म उपाग्मुषुश्च मेऽन्तर्जामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रातिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे यत्नेन कल्पन्ताम् आग्रायणश्च मे वैशवदेवश्च मे ध्रुवश्च मे वैशवानारश्च म ऐन्द्राग्नश्च मे महावैशवदेवश्च मे मारुतवतीयाश्च मे निखकेवल्यश्च मे सावितरश्च मे सारस्वतश्च मे पात्नीवातश्च मे हारियो जानश्च मे यत्नेन कल्पन्ताम् श्रुतश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे दिगवाणे च मे पूतभृच्च म आधवानि यश्च मे वेदिश्च मे बर्हिश्च मे बभृतश्च मे स्वगाकारश्च मे यत्नेन कल्पन्ताम् अग्निश्च मे घर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मे शवा मे दश्च मे पृथिवी च मे दितिश्च मे द्यौश्च मेऽङ्गुलयः शकवारयो दिशश्च मे यत्नेन कल्पन्ताम् व्रतं च म ऋतवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे ऊर्वष्ठीवे बृहद्रथन्तरे च मे यत्नेन कल्पन्ताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च म त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे म एकविंशतिश्च म त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे तत्रिंशच्च मे त्रयस्त्रिंशच्च मे यत्नेन कल्पन्ताम्। चतस्रश्च मेऽष्टौ च मेऽष्टौ च मे 12 च मे 12 च मे 16 च मे 16 च मे 20 मे 20 मे 24 मे 24 मे 28 मे 28 मे 32 मे 32 मे 36 मे 36 मे 40 मे 40 मे 44 मे 44 मे 48 मे जज्ञेन कल्पन्ताम् त्र्यविश्च मे त्र्यवी च मे द्वितीयवाट् च मे द्वितीयौ हि च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्जवाट् च मे तुर्जौ हि च मे जज्ञेन कल्पन्ताम् पष्ठवाट् च मे पष्ठौ हि च म उक्षा च मे वशा च म रेखावश्च मे वेहच्च मे नडवांश्च मे धेनुश्च मे जज्ञेन कल्पन्ताम् वाजाय स्वाहा प्रसवाय स्वाहा बीजाय स्वाहा करतवे स्वाहा वासवे स्वाहा हर्पतये स्वाहा ने मुग्धाय स्वाहा मुग्धाय वैनगुंशिनाय स्वाहा विनगुंशिना आन्त्यायनाय स्वाहान्त्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहा धिपतये स्वाहा प्रजापतये स्वाहा इयन्ते राण्मित्राय जन्तासि जमन ऊर्जेत्वा वृष्ट्यैत्वा प्रजा नान्तवाधिपत्याय आयुर्जज्ञेन कल्पतां प्राणो जज्ञेन कल्पतां चक्षुर्जज्ञेन कल्पताग्गुश्रोत्रं जज्ञेन कल्पतां वाग्यज्ञेन कल्पतां मनो जज्ञेन कल्पतामात्मा जज्ञेन कल्पतां ब्रह्मा जज्ञेन कल्पतां ज्योतिर्जज्ञेन कल्पताग्गुस्वर्जज्ञेन कल्पतां पृष्ठां जज्ञेन कल्पतां जज्ञो जज्ञेन कल्पतां स्तोमश्च जजुश्च ऋक्च साम च बृहच्च रथन्तरं च स्वर्देवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूमभ्वेट् स्वाहा वाजस्यानुप्रसवे मातरं महीमदितिन्नामवचसा करामहे दस्यामिदं विश्वं भुवनमाविवेश तस्यान्नो देवाः सविता धर्मसा विखत विश्वे अद्य मारुतो विश्व ऊति विश्वे भवन्तवगनायाः समिद्धाः विश्वेनो देवा अवसागमन्तु विश्वमस्तु द्रविणं वाजो अस्मे वाजो नः सप्त प्रदिशशतस्रो वा परावतः वाजो नो विश्वैर्देवैर्धनसाता विहावतु वाजो नो अद्य प्रसुवाति दानं वाजो देवां ऋतुभिः कल्पयाति वाजो हिमा सर्ववीरं जजान विश्वा आशा वाजपतिर्जयेयम्। वाजः पुरस्तादूतमध्यतो नो वाजो देवान्हविखा वर्धयाति वाजो हिमा सर्ववीराञ्चकार सर्वा आशा वाजपतिर्भवेयम् सम्मा सृजामि पयसा पृथिव्याः सम्मा सृजाम्यद्भिरोखधिभिः सोऽहं वाजग्मुसनेयमग्ने पयः पृथिव्यां पय ओखधिखुपयो दिव्यान्तरिक्षे पयोधाः पयसवतीः प्रतिशाः सन्तु मह्यम् देवस्य यत्वा सवितुः परसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् सरस्वत्यै वाचो जन्तुर्जन्त्रेणाग्नेः साम्राज्येनाभिषिञ्चामि ऋताखाडऋतधामाग्निर्गन्धर्वस्तस्यौखधयोऽप्सरसो मुदो नाम स न इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा वार्ताभ्यः स्वाहा सगुंहितो विश्वसामासूर्जो गन्धर्वस्तस्य मरीचयोऽप्सरस आयुवो नाम स न इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा वार्ताभ्यः स्वाहा सुखुम्णः सूर्यरसमिश्चन्द्रमा गन्धर्वस्तस्य नक्षत्राण्यप्सरसो भेकुरयो नाम स न इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा वार्ताभ्यः स्वाहा इखिरो विषवव्यचा वातो गन्धर्वस्तस्यापो अप्सरस ऊर्जो नाम स न इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा वार्ताभ्यः स्वाहा भुज्युः सुपर्णो जज्ञो गन्धर्वस्तस्य दक्षिणा अप्सरसस्ता वा नाम स न इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा वार्ताभ्यः स्वाहा प्रजापतिर्विश्वकर्मा मनो गन्धर्वस्तस्य ऋक्सामान्यप्सरस एष्टयो नाम स न इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा वार्ताभ्यः स्वाहा स नो भुवनस्य पते प्रजापते जस्यत उपरि गृहाजस्य वेह अस्मै ब्रह्मणे स्मै क्षत्राय महि शर्म दच्छ स्वाहा समुद्रो सीनाभस्वानार्द्रदानुः शम्भूर्मयो भूरभिमा पाहि स्वाहा मारुतो सीमारुताङ्गणः शम्भूर्मयो भूरभिमा पाहि स्वाहा वस्यूरसि दुवस्वाञ्छम्भूर्मयो भूरभिमा पाहि स्वाहा जास्ते अग्ने सूर्ये रुचो दिवमातन्वन्ति रश्मिभिः ताभिर्नो अद्य सर्वाभिरुचे जनाय नस्कृधि जावो देवाः सूर्ये रुचो गोखवशवे खुजारुचः इन्द्राग्नीताभिः सर्वाभिरुचान्नो धत्त बृहस्पते रुचान्नो धेहि ब्राह्मणे खुरुचग्राजसुनस्कृधि रुचां विषये खुशूद्रे खुमायि धेहि रुचारुचम् तत्त्वाजामि ब्रह्मणा वन्दमानस्तदा शास्ते यजमानो हविर्भिः। अहेडमानो वरुणेह बोध्युरुषग् समान आयुः प्रमुखीः स्वर्णघर्मः स्वाहा स्वर्णशुकः स्वाहा स्वर्णशुक्रः स्वाहा स्वर्णज्योतिः स्वाहा स्वर्णसूर्यः स्वाहा अग्निञ्जुनज्मिषवसा घृतेन दिव्यग्ं सुपर्णं वयसा बृहन्तम् तेन वयङ्गमेम ब्रधनस्य विष्टापग्गुसवो रुहाणा अधिनाकमुत्तमम् इमौ ते पक्षावजरौ पतत्रिणौ जाभ्याग्गुरक्षाग्गुस्यपहग्गुस्यग्ने ताभ्यां पते मासुकृतामुलोकञ्जत्र अरेखयो जग्मुः प्रथमजाः पुराणाः इन्दुर्दक्षः श्येन अरेता वा हिरण्यपक्षः शकुनो भूरण्युः महान् सदस्थे ध्रुव आनिखत्तो नमस्ते अस्तु मामाहिगुंसीः दिवो मूर्धासि पृथिव्या नाभिरुर्गपामोखधीनाम् विषवायुः शर्म सप्रथा नमस्पथे विषवस्य मूर्धन्नधितिष्ठसि श्रिताः समुद्रे ते हृदयमप्स्वायुरपो दत्तो दधिं भिन्त दिवसपर्जन्यादन्तरिक्षात् पृथिव्यास्ततो नो वृष्ट्याव इष्टो जज्ञो भृगुभिराशीर्दावसुभिः तस्य न इष्टस्य प्रीतस्य द्रविणेहागमेः इष्टो अग्निराहुतः पिपर्तु न इष्टगुंहविः स्वगेदं देवेभ्यो नमः जदाकूतात् समसुस्रोद्धृदो वा मनसो वा संभृतं चक्षुको वा तदनुप्रेतसुकृतामुलोकञ्जत्र अरेखयो जग्मुः प्रथमजाः पुराणाः एतग्गुं सधस्थपरिते ददामि जमावहाच्छेवधिञ्जातवेदाः अन्वागन्ता जज्ञपतिर्वो अत्र तग्गुस्मजानीत परमेभ्यो मन्न एतं जानाथ परमेभ्यो मन्देवाः सधस्थाभिदरूपमस्य जदागच्छात् पथिभिर्देवयानैरिष्टापूर्ते कृणवाथा वीरस्मै उद्बुध्यस्वाग्ने प्रतिजागृहीत्वामिष्टापूर्ते सग्गुं सृजेथामयञ्च अस्मिन् सदस्थे अध्युत्तरस्मिन् विश्वे देवा जजमानश्च सीदत जेन वहसि सहस्रञ्जेनाग्ने सर्ववेदसम् माञ्जज्ञान्नो न यस्वर्देवे खुगान्तवे परस्तरेण परिधिना सृचा वेद्या च बर्हिखा ऋचे माञ्जज्ञान्नो न यस्वर्देवे खुगान्तवे जद्दत्तं जत्परादानं जत्पूर्ताञ्जाश्च दक्षिणाः तदग्निर्वैषवकर्मणाः स्वर्देवे खुनो दधत यत्र धारा अनपेता मधोर्घृतस्य च जाः तदग्निर्वैषवकर्मणाः स्वर्देवे खुनो दधत। अग्निरश्मि जन्मना जातवेदा घृतं मे चक्षुरामृतं मा आसन्न अर्कस्त्रिधातुरजसो विमानो जसरो घर्मो हविरश्मि नाम रेचो नामास्मि जजुग्मुखी सामानि नामास्मि जे अग्नयः पाञ्चजन्या अस्यां पृथिव्यामधि ऋचो नामास्मि जजुग्मुखी सामानि नामास्मि जे अग्नयः पाञ्चजन्या अस्यां पृथिव्यामधि तेखामसित्वामुत्तमाः प्रणो जीवातवे सुव वार्त्रहत्याय शवसे प्रेतनाखास्याय च इन्द्रत्वा वर्तयामसि सहदानुं पुरुहूतक्षियन्तमहस्तमिन्द्रसंपिणक्कुणारुम् अभिवृतरां वर्धमानं पियारुमपादमिन्द्र तव सा जघन्थ विना इन्द्रमृधो जहिनी चा प्रेतन्यतः जो अस्माहु अभिदासत्यधरङ्गमया तमः मृगो न भीमः कुचरो गिरिष्ठाः परावत आजगन्था परस्याः श्रेगग्मुसग्मुषाय पविमिन्द्रतिगमां विशत्रून्ताढिभिमृधो नुदस्व वैश्वानरो न ऊतया आप्रयातु परावतः अग्निर्नः सुष्टुतिरूप पृष्टो दिवि पृष्टो अग्निः पृथिव्यां पृष्टो विषवा ओखधीरा विवेश वैश्वानरः सहसा पृष्टो अग्निः स नो दिवा सरिखस्पातु नक्तम् अश्यामतङ्काममग्ने तवोति अश्यामरयिगुरयिवः सुवीरम् अश्यामब्बाजमभिवाजयन्तोऽश्यामद्युम्नमजराजरन्ते वयन्ते अद्य ररिमाहि काममुत्तानहस्तानमसोपसद्य जधिष्ठेन मनसा जक्षिदेवानसरेधता मन्मना विप्रो अग्ने धामच्छदग्निरिन्द्रो ब्रह्मा देवो बृहस्पतिः सचेतसो विश्वे देवा जज्ञं प्रावन्तु नः शुभे त्वञ्जविष्ठदाशुखोऽन्रें हे पाहि शृणुधि गिरः रक्षातो कामो।